ஸ்ரீ குருபியோ நமக அனைவருக்கும் நமஸ்காரம் நாம் ஸ்ரீ பிரம்மாண்ட புராணத்தில் பிரகலாத அருளிய ஸ்ரீ நரசிம்ம கவச்சம் பாராயணம் செய்யலாம் கூப்பிட்ட குரலுக்கு ஓடி காப்பவர் நாளை என்ற சொல்லை அறியாதவர் நரசிம்மூர்த்தி அத்தகைய அற்புத தெய்வமான நரசிம்மனின் புகழை போற்றும் ஸ்ரீ நரசிம்ம கவச்சம் மிகவும் சக்தி வாய்ந்ததாக பிரம்மாண்ட புராணம் சொல்கிறது இது மந்திரங்கள் அனைத்திற்கும் ராஜாவாக போற்றப்படுகிறது பிரகலாதனால் அருளப்பட்ட மிகவும் சக்தி வாய்ந்த கவச்சம் இந்த கவச்சத்தை யாரொருவர் ஒருவர் பாராயணம் செய்கிறார் அவர்களுக்கு கிரகங்களால் ஏற்படும் தீமைகள் நீங்கி வளமான வாழ்க்கை கிடைக்கும் அளவிட முடியாத பல அற்புதமான பலன்களை அள்ளி தருவதுடன் நிஜமான கவச்சம் போல் இருந்து நம்மை அனைத்து சூழ்நிலைகளும் காக்கும் அற்புத ஸ்தோத்திரம் இது அதை இந்த நன்னாளில் பாராயணம் செய்து பலன் பெறுவோம் ஸ்ரீ நரசிம்ம கவச்சம் नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरु श्रितम् चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशम् पीतनिर्मलवासनम् इन्द्रादिसुरमौलिस्त स्फुरन् विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मतासविनयं यमाणं मुदान्वितं स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत् नृसिंहो मिशिरः पातु लोकरक्षात्मसम्भवः सर्वगोपीस्तम्भवासः पालं मे रक्षतु ध्वनिं नृसिंहोमिदृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहरिर्मुनिवर्यस्तुतिप्रियः नासां मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहोरसनाम वक्त्रं पातु विन्दुवदनख सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठं दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयं योगिसाद्यश्च निवासं पातु मे हरिः मद्यं पातु हिरण्याक्ष वक्षः कुक्षिविदारणः नाभिं मे पातु नृहरिः स्वनाभिब्रह्मसंस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिम् गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपदृक् मनोभवः पातु जानुनी नररूपदृक् जङ्गे पातु दराबार हर्ता योऽसौ नृकेसरी सुरराज्यप्रदः पातु पादौ मे नृहरीश्वरः पुरुषः पातु मे सर्वशस्तनुम् महोग्रः पूर्वतः पातु महावीराग्रजोग्नितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैरृतौ पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यां सौम्याम्भूषणविग्रहः ईशान्यां पातु भद्रोमे सर्वमङ्गलदायकः संसारभयदः पातु मृत्योर्मृत्युर्नृकेसरि इदं नृसिंहकवचम् प्रह्लादमुखमण्डितम् भक्तिमान्यः नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् दनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं प्राप्नोत्य संशयं सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदिव्याणां ग्रहणां विनिवारणम् वृश्चिकोरगसम्भूत विशापहरणं परं ब्रह्मराक्षसयक्षाणां दूरेत्सारणकारणम् भूर्जे वा तालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्ध्येयुः युः कर्म सिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पटे नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति द्वात्रिंशतिसहस्राणि पटे चुद्धात्मनामृणां कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणं तिलकं विन्यसेद्यस्तु तस्य ग्रहभयं हरेत् त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्रय प्राशयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरेत् तस्य रोगाः प्रणश्यन्ति ये च स्युः कुक्षिसम्भवाः किमत्र बहुनोक्तेन नृसिंहसदृशो भवेत् मनसा चिन्तितं यत्तु सतच्चाप्नोत्य संशयं गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हटन्तम् रूपयन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं गूर्णयन्तं शरणिकरशतैर्दिव्यसिंहं नमामि इति श्रीब्रह्माण्डपुराणे प्रह्लादोक्तं श्रीनरसिंहकवचं सम्पूर्णम्